अमृतेन कृतं शान्तं दिव्यभोगसमन्वितं दिग्देवता समायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययम् सर्वमौढापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमालभेत् अथातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः आदितये विदीर्थे स्नात्वा उदेत्य शुचिः रजतो ब्रह्मचारी शुभ्रभासा देवाभिमुखः स्थित्वा आत्मनिदेवता स्थापयेत् प्रजनने ब्रह्मरतिष्ठतु पादयो विष्णुस्तिष्ठतु हस्तयो नरस्तिष्ठतु बाह्वो लिङ्गस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनौ तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तु ऊर्ध्वादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वजो शिवाशङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतो निर्ज्वालामालापरिवृतस्तिष्ठतु सर्वे शृङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु मागुं रक्षन्तु ॐ अग्निर्मे वाजिश्रितः वाहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुः